నేడు పుట్టినరోజు, పెళ్లిరోజు మరియు ఇతర వేడుకలు జరుపుకుంటున్న భక్తుల గోత్రనామాలతో స్వర్ణగిరి శ్రీ వెంకటేశ్వర స్వామివారి సహస్రనామార్చన జరిపించిన ఆలయ అర్చక స్వాములు कल्याणी नामधेयः चतुर्भुजान्तवान्तवानां चरसालगोत्रोद्भवस्य रामकृष्ण द्रवलेश्वरी नामधेयः चतुर्भुजान्तवान्तवानां नामिलगोत्रोद्भवस्य आत्मगुरु सुब्रह्मण्यं चेन्नामधेयः चतुर्भुजान्तवान्तवानां त्रिशतगोत्रोद्भवस्य पाण्डुरङ्ग नामधेयः चतुर्भुजान्तवान्तवानां गणगोत्रोद्भवस्य रविकुमार नामधेयः चतुर्भुजान्तवानां अच्युतगोत्रोद्भवस्य उदयकिरण नामधेयः चतुर्भुजान्तवानां विजयपुर गोत्रोद्भवस्य श्री वेणुगोपाल नामधेयः राजानामधेयः चतुर्भुजान्तवानां भारद्वाज गोत्रोद्भवस्य सुब्बाराव नामधेयः चतुर्भुजान्तवानां त्रिवर्धन गोत्रोद्भवस्य कटकेरी किरण नामधेयः चतुर्भुजान्तवानां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयु आरोग्य ऐश्वर्य धन निर्माण धर्म मोक्ष चरित्रविद्या फल पुरुषार्थ सिद्धार्थ आध्यात्मिक आदेव आदित्य तापत्र निवारण श्री स्वर्णगिरि वेंकटेश्वर स्वामिनः परिपूर्ण अनुग्रहेण सहस्रनामार्चनाञ्जलिश्येत्सङ्कल्प्य ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम त्रिधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम शंकरसराय नमः ओम वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः ओम पुरुषोत्तमाय नमः मधोक्षदाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम